अतात्मानम् अतात्मानं शिवात्मानं ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् त्रिनेत्रं गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् नीलग्रीवं नागयज्ञोपवीतिनम् व्याघ्रचर्मोत्तरीयम् च वरेण्यमभयप्रदम् कमण्डल्वक्षसूत्राणाम् धारिणम् शूलपाणिनम् ज्वलन्दम् पिङ्गलजटा शिखामुद्योदारिणम् वृषस्कन्दसमारूढम् उमादेहार्ददारिणम् अमृतेनाप्लुतम् शान्तम् दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तम् सुरासुरनमस्कृतम् नित्यं च शाश्वतम् शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रम् वै विश्वरूपिणम् एवम् ध्यात्वा ततो यजनमारभेत अतातो रुद्रस्नानार्चनाभिषेकविधिम् या आख्यास्यामः आदित एव स्नात्वा उदेत्य शुचिः ಪ್ರಗತ ಬ್ರಹ್ಮಚಾರೀ ಶುಕ್ಲವಾ ದೇವಾಮುಖಿತ್ ಆತ್ಮನಿ ಹಸ್ತಯೋರ್ ಪ್ರಜನೇ ಬ್ರಹ್ಮತಿಷ್ಟ ಪಾದುಸ್ತಿಷ್ಟ ಹೋರ್ಹರತಿಷ್ಟ ಬಾಹ್ಯೋರಿಂದ್ರಸ್ತಿಷ್ಟ ಅಗ್ನಿಸ್ತಿಷ್ಟದೇ ಶಿವಸ್ತಿಷ್ಟೋ ಕಂಠೇ ವಸವಸ್ತಿಷ್ಟೋ वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्न्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायाम् वामदेवस्तिष्ठतो पृष्ठे पिनाकी तिष्ठतो पुरतः शूली तिष्ठतो पार्श्वयो शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतोऽग्निर्ज्वाला मालापरिवृतस्तिष्ठन्तु सर्वेष्वङ्गेषु सर्वा देवता यतास्तानम् तिष्ठन्तु माम् रक्षन्तो अग्निर्मे वाचि श्रुतः हृदये वा हृदयम् मयि अहममृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रुतः प्राणो हृदे हृदयम मयि अहम अमृत ब्रह्मणे सूर्यो मे चक्षुषृदग चक्षुर्दये हृदय मयि अमृते अमृत ब्रह्मणे चंद्रमा मे मनस हृदग मनोहृदे हृदय मयि अहमृते अमृत ब्रह्मणे दिशो मे श्रोत्रेता श्रोत्रगं हृदये कृतगं मयि अहममृते अमृतं ब्रह्मणे आपो मे रेतस श्रुताः रेतो हृदये कृतगं मयि अहममृते अमृतं ब्रह्मणे पृथिवी मे शरीरे श्रुताः शरीरगं हृदये कृतगं मयि अहमृते अमृतम् ब्रह्मणे ओषधि वनस्पतयो मे लोमसुश्रुताः लोमाणि घृतगे कृतगं मयि अहमृते अमृतम् ब्रह्मणे इन्द्रो मे बले श्रुतग बलगं हृतगे कृतगं मयि अहमृते अमृतम् ब्रह्मणे पर्जन्यो मे मूर्ध्नश्रुतगमूर्धा कृतगे खुरदा जम्मा ये अहम् अमृतं ब्रह्मणे ईशानों में मन्योष खुरदा का मन्योर खुरदा के खुरदा अमृतं ब्रह्मणे आत्मा मा आत्मनिष्ठ खुरदा आत्मा खुरदा के खुरदा जम्मा ये अमृतं ब्रह्मणे पुनर्म आत्मा पुनरायुरागा आते पुनः प्राणः पुनराकूतमागा आत् वैश्वानरो रश्मिभिर्वावृदानः अन्तस्तिष्टत्वमृतस्य गोपाः अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् चन्दः सकलस्य रुद्राद्यायस्य श्रीरुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायैति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ओम् अग्निहोत्रात्मने अङ्गुष्टाभ्याम् नमः दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः चातुर्मास्यात्मने मध्यमाभ्याम् नमः निरूढपशुबन्दात्मने अनामिकाभ्याम् नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्याम् नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायैव षट् निरूढपशुमन्दात्मने कवचाय हुम् ज्योतिष्टोमात्मने नेत्रयाय वौषट् सर्वक्रत्वात्मने अस्त्राय फट भूर्भुवः सुवरोमिति दिग्बन्धः ज्ञानम् आपातालनवस्तलान्त भुवनब्रह्माण्डमाविस्फुरत् ज्योतिःस्पाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्राणुवाकाम् जपन् ज्याये दीप्सित सिद्धये ध्रुवपदं विप्रोपिशेच्छिवम् ब्रह्माण्डव्याप्तदेहापसित हिमरुचा भासमाणा भुजङ्गैः कण्ठे कालाः कपर्दा कलितशिकला चण्डको दण्डहस्ताः त्रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्त प्रकटितविभवानः प्रगच्छन्तु सौख्यम् ओघना आम् त्वा गणपतिगंहवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोति विक्सीदसादनम् महागणपतये नमः शं च मे मयश्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शिरं च मे लयश्च मृतं च मे मृतं च मे यक्ष्मं च मे न मयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः